श्रीगुरुभ्यो नमः। श्रीमान् वेङ्कटनाथार्य कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। पूर्वतनभागे विभीषणशरणागतिः, रामाय तत्सचिवानां विभीषणविषयकः परामर्शः, मन्त्रिजनानां मतानि श्रुत्वा शरणागतवत्सलस्य करुणासागरस्य रघुनन्दनस्य विभीषणविषयकः पुनः निष्कर्षः कः, रामेण कृतः विभीषणानुग्रहः इत्येमे अंशाः परिशीलिताः। भागेऽस्मिन् अग्रिमः घट्टः सेतुनिर्माणमिति। तत्रापि विशिष्य अस्मिन् भागे समुद्रराजानं प्रति रामकृतप्रार्थना, निरुत्तरं समुद्रं दृष्ट्वा रामस्य कोपः, सेतुनिर्माणाय नलस्य व्यवस्था, वानराणां परिश्रमः, सेतुनिर्माणव्यवधिः तत् परिमाणञ्च इत्येमे अंशाः चर्च्यन्ते। यदा विभीषणः रामसेनायाम् अङ्गः सञ्जातः तत्र शत्रुसैन्यस्य बलाबलविचारः प्रचलति। ततोप्यग्रे रामः विभीषणं समुद्रतरणाय कः उपायः इति पृच्छति। तदधुनैव शरणागत्या रामानुग्रहं प्राप्तवतः विभीषणस्य अन्योपायः नास्फुरत् इति भाति। स कथयति, सागरं शरणं गच्छ इति। अस्मदपेक्षयापि अवरं प्रति शरणं गच्छेम, तत्र न किमपि प्रयोजनं सेत्स्यति। इदं तथ्यं निरूपयितुमेव रामः विभीषणकथनानुसारं पूर्वस्यां दिशि दर्भान् प्रसार्य समुद्राभिमुखः सन् शयनं करोति। दिनत्रयस्य उपवासः क्रियते अनेन। अयं विषयः मूले इत्थं प्रस्तावितः। एवमुक्तस्तु धर्मात्मा प्रत्युवाच विभीषणः समुद्रं राघवो राजा शरणं गन्तुमर्हति। राघवो राजा समुद्रं शरणं गन्तुमर्हति। ततः सागरवेलायां दर्भानास्तीर्य राघवः अञ्जलिं प्राङ्मुखः कृत्वा प्रतिशिष्ये महोदधे। अत्र प्रतिशिष्ये इत्यस्य पदस्य प्रयोगः द्रष्टव्यः विशिष्य। को अर्थः अस्य शब्दस्य इत्युक्तौ, यस्मिन् कस्मिन्नपि कर्मणि सिद्धिपर्यन्तं यदि एकत्र उपविशामः तदानीं तस्य उपवेशनस्य शयनस्य वा प्रतिशयनम् इत्यनेन शब्देन व्यवहारः दृश्यते। अतः प्रतिशिष्ये समुद्रम् अथवा महोदधेः अञ्जलिं प्राङ्मुखः कृत्वा प्रतिशिष्ये। आदौ ततः सागरवेलायां दर्भान् आस्तीर्य राघवः प्राङ्मुखं दर्भान् आस्तीर्य अञ्जलिं प्राङ्मुखः कृत्वा प्रतिशिष्ये महोदधे। यदा एवं दिनत्रयस्य उपवासोत्तरमपि सागरः मार्गदायी नाभवत्, स्वं रूपमपि न दर्शयामास, तदा रामः क्रोधेन बाणप्रयोगं कृत्वा सागरं क्षोभयिष्यामि इति निश्चिनोति। गोसहस्रप्रदातारं ह्युपाधाय भुजं महत् अद्य मे तरणं वा अथ मरणं सागरस्य वा। तस्य रामस्य सुप्तस्य कुशास्तीर्णे महातले नियमादप्रमत्तस्य निशास्तिस्रो अभिजग्मतुः। अर्थात् रात्रित्रयम् एवं यापितवान् इत्यर्थः। स त्रिरात्रोषितस्तत्र नयज्ञो धर्मवत्सलः उपासत तदा रामः सागरं सरितां पतिम्। अस्यैव वर्णनं महावीरवैभवे इत्थं कृतं वर्तते। अत्र चूर्णिका प्रतिशय्यनभूमिकाभूषितपयोधिपुलिना, अर्थात् रामकृतप्रार्थना। दर्भान् आस्तीर्य पूर्वस्यां दिशि अञ्जलिं प्राङ्मुखः कृत्वा प्रतिशिष्ये महोदधिम् इति यदुक्तं तत्र फलितार्थः यः वर्तते तस्यैव उल्लेखः
अस्यां चूर्णिकायाम् अस्माभिः द्रष्टुं शक्यते। आदौ प्रतिपदार्थः प्रतिशयनम्, अर्थात् यथा पूर्वमुक्तं प्रायोपवेशकर्मणि कार्यसिद्धिपर्यन्तम् उपवेशनं प्रतिशयनम् इत्युच्यते, अर्थात् समीपशयनम् इत्यर्थः। भूमिका अर्थात् तद्वेषधारणे तत्पात्रपोषणे इत्यर्थः। वस्तुतः परमात्मनः समुद्रं प्रति याचना कर्तव्या इति न कोऽपि निर्बन्धः अथवा आवश्यकता। तथापि अधुना मनुष्यजीवने मानवमात्रः सन् वर्तते रामः। अतः परमात्मनः काचित् भूमिका वर्तते अत्र, अर्थात् पात्रपोषणं। तदाधारीकृत्य भूषित अर्थात् अलङ्कृत, पयोधिः सागरः, पुलिनम् अर्थात् सैकतं सिकतमयम् इत्यर्थः। आहत्य तात्पर्यमित्थं वक्तुं शक्यते, लङ्काप्राप्तौ अवरोधभूतं सागरं मार्गदर्शनाय सम्प्रार्थयन् तत्समीपे शयनावसरे तत्रस्थसैकतेन अलङ्कृतः रघुरामः, तस्य सम्बुद्धिः सम्बोधनम्। अथवा मनुष्यभावं प्रदर्शयन्, अर्थात् न तत्त्वतः केवलं पात्रपोषणार्थं समुद्रं प्रार्थयन् तत्सविधे शयनावसरे सैकतेन अलङ्कृताङ्गः करुणासागरः इत्यर्थः। एवं रघुनन्दनस्य विधिवत् प्रार्थनयापि सागरः मार्गदर्शनं नाकरोत्, न वा तत्पुरतः समागतोऽस्ति। अनेन इदं तथ्यं निरूपितं यत् असमर्थानां पुरतः प्रार्थना वा शरणागतिर्वा न फलति इति। अस्यैव उल्लेखः रामः स्वयं करोति। असामर्थ्यफलाह्येते निर्गुणेषु सतां गुणाः, आत्मप्रशंसिनं द्रष्टुं धृष्टं विपरिधावनं, सर्वत्रोत्सृष्टदण्डं च लोकाः सत्कुरुते नरं, न साम्ना शक्यते कीर्तिर्न साम्ना शक्यते यशः। साम्ना सामोपायेन तत्र समाधानं न प्राप्नुमः, यशो वा कीर्तिर्वा साम्ना न सेत्स्यति इति। सत्पुरुषाणां गुणाः दयारहितेषु दुष्टेषु असफलाः एव भवन्ति। अतोऽयं समुद्रः दण्ड्य एव। क्षमया हि समायुक्तं ममायं मकरालयः, असमर्थं विजानाति धिक्क्षमामीदृशे जने। मार्गदर्शनाय प्रार्थयन्नस्ति इति अयं समुद्रः माम् असमर्थं मनुते, मम सामर्थ्यं न विजानाति अयम्। एवञ्च अग्रे लक्ष्मणमादिशति, चापमानय सौमित्रे शराश्चाशीविशोपमान्, समुद्रं शोषयिष्यामि पद्भ्यां यान्तु प्लवङ्गमाः। समुद्रे जलमस्तीति खलु अस्य अहङ्कारः। चापमानय, मम चापम् आनय, सौमित्रे समुद्रं शोषयिष्यामि, मम प्रभावः कः इति प्रदर्शयिष्यामि, येन समुद्रे बिन्दुमात्रमपि जलं नावशिष्यते। तदानीं पद्भ्यामेव यान्तु प्लवङ्गमाः। हरिसेना पद्भ्यामेव यान्तु। यदि जलं नास्ति तर्हि पद्भ्यां यान्तुं शक्यते खलु। अत्र गोविन्दराजीये निर्गुणं वशीकर्तुं सगुणमानय इति गुणशब्दस्य अनेकाः अर्थाः वर्णिताः। यथा गुण इति शब्दस्य स्वभावः, धर्मः यदि क्रियापदत्वेन उपयुज्यते तदा गणितशास्त्रे उच्यमानः गुणकम् इत्यादि अर्थाः भवन्ति। एवमेव अन्यः अर्थः धनुषि आबद्धमानः तन्तुः इत्यपि गुणशब्दस्य तत्रापि व्यवहारो दृश्यते। अत्र निर्गुणम् अर्थात्
सत्स्वभावरहितं वशीकर्तुम् अर्थात् समुद्रं वशीकर्तुं निर्गुण अर्थात् तं समुद्रं निगृहीतुं सगुणं गुणेन बद्धं चापमानय इति गम्यते अर्थः। अन्योपि कश्चन विशेषः चापमिति एकवचने शरान् इति बहुवचनप्रयोगः दृश्यते। रामबाणः अमोघः, यत्र एकेनैव बाणेन समुद्रं सागरं शोषयितुं रामः शक्नोति, तत्र एकाधिकानां बाणानां प्रयोगः कुतः इति प्रश्नः स्यात्। न केवलम् एकस्य समुद्रस्य अपि तु सप्तानामपि समुद्राणां शोषयितुमिच्छया अथवा कोपातिशयेन स्वबलम् अज्ञात्वा वा एतादृशप्रयोगः इति गम्यते व्याख्या। एवम् अग्रे ब्रह्मास्त्रप्रयोगे उद्यतं रामं पुरतः आजगाम महोदधिः कथयति च विधास्ये येन गन्तासि विसहिष्येऽप्यहं तथा न ग्राहाः विधमिष्यन्ति यावत् सेना तरिष्यति हरीणां तरणे राम करिष्यामि यथा स्थलं करिष्यामि यथा अपेक्षितं तथा स्थलं करिष्यामि यथा यावत्पर्यन्तं रामसेना एतस्मात् अपरं तीरं न प्राप्नोति तावत्पर्यन्तं ग्राहाः मकराः अपि कपीनां हानिः न कुर्युः तथा विधास्ये तथा करोमि इत्यर्थः। अग्रे स्वयं सागरः परामृशति यत् हरिसेनायां नलः इति कश्चन विश्वकर्मणः पुत्रः वर्तते। स एव अस्य सेतोः निर्माणे योग्यः इति स एव कथयति सागरः। अयं सौम्यनलो नाम तनयो विश्वकर्मणः पित्रा दत्तवरः श्रीमान् प्रीतिमान् विश्वकर्मणः एष सेतुं महोत्साहः करोतु मयि वानरः तदहं धारयिष्यामि यथा ह्येषे पिता तथा यथा पिता तथा पुत्रः। विश्वकर्मणः पुत्रः अयं नलो नाम तव सेनायां वानरेषु कश्चन वर्तते। स एव योग्यः अस्य सेतोः निर्माणे इति स्वयं प्रकटयति। एतदुत्तरं नलः स्वयमुत्थाय सेतुबन्धनाय अहं सेतुं करिष्यामि विस्तीर्णे मकरालये इति प्रकटयति। रामाज्ञाम् अनुपालयन्तः हरिवीराः उत्तरे एव क्षणे तत्रस्थपर्वतान् शिलान् उत्पेतुमारभन्ते। ततो विसृष्टा रामेण सर्वतो हरिपुङ्गवाः उत्पेततुर्महाहरण्यं हृष्टाः शतसहस्रशः समुद्रं क्षोभयामासुर्निपतन्तः समन्ततः सूत्राण्यन्ये प्रगृह्णन्ति ह्यायन्तं शतयोजनं नलश्चक्रे महासेतुं मध्ये नदनदीपतेः स तदा क्रियते सेतुर्वानरैर्घोरकर्मभिः। अयमेव घटनाक्रमः रघुवीरगद्ये एवमुपवर्णितः। प्रलयशिखिपरुषविशिखशिखाशोषिताकूपारवारिपूर। अत्र प्रतिपदार्थः प्रलयशिखी कल्पान्ते लोकस्य प्रणाशाय क्रियमाणः अग्निः प्रलयशिखी प्रलयाग्निः इत्युच्यते। परुष घोर विशिखः अर्थात् अत्र ब्रह्मास्त्रेण अभिमन्त्रितः शरः इत्यर्थः। शिखया अर्थात् बाणस्य शिखा अग्रभागः शोषितः निर्जलं कृतवतः आकूपारः समुद्रः। वारिपूर सागरप्रवाहः येन सह इति अध्याहार्यम्। आहत्य तात्पर्यं कल्पान्ताग्निसदृशतेजोमयेन बाणाग्रेण सागरः शोषितः येन सह इति तात्पर्यं भवति। अत्र रामस्य कोपाग्नेः तीव्रता कल्पान्त आग्निना सह कृतः। कल्पान्ताग्निवत् अत्यन्त तेजः
तेजोमयः घोरः अयं कोपः इत्यर्थः। सेतुनिर्माणक्रमे अनेकाः लोकोक्तयः अथवा प्रादेशिककथाः सुप्रसिद्धाः सन्ति। शिलासु वानराः राम इति लिखन्ति स्म, तदुत्तरं जले ताः प्लवन्ते स्म इत्यादि। किन्तु मूलरामायणे रामनामोल्लेखनपुरस्सरं शिलाः समुद्रे क्षिप्ताः इति नोपलभ्यते। न वा तादृशकथनैः मूलांशस्य बाधोऽस्ति, अतः स्वीकुर्मः। तादृशीमेव एकां कथाम् अथवा लोकगाथाम् अत्र श्रावयामि। सेतुनिर्माणकाले कदाचित् रामनामाङ्कितानां शिलानां प्लवनं दृष्ट्वा रामः स्वयं चकितः। कथमिव भारभूताः अपि शिलाः मन्नामोल्लेखनेन जले तरणयोग्याः भवन्ति इति आश्चर्येण एकस्यां रात्रौ स्वयमस्य परिशीलनं कार्यम् इति उद्युक्तः परितः न कोऽपि वर्तते वा इति निश्चित्य शिलायाम् एकायां राम इति उल्लिख्य स्वयं जले क्षिपति रामः। आश्चर्यं नाम शिला निमज्जिता जाता। तद्वीक्ष्य आघातं प्राप्तवानिव न अन्येन केनचित् दृष्टमिति दृश्यते इति दृढीकर्तुम्, अर्थात् इयं घटना एकेन अवरेण वानरेणापि यत् साधितं राम इति उल्लिख्य जले क्षिप्तस्य वस्तुनः तरणं तद् मया साधयितुं न शक्यते इत्ययम् अंशः न कोऽपि जानीयात् इति परितः पश्यति रामः, न कोऽपि पश्यन्नस्ति इति। तत्रैव वर्तते हनुमान्। प्रवृत्तं सर्वं दृष्टवानयम्। एवं वानराणां लेखने मम लेखने च को भेदः? अनेन तेषां शिलाः प्लवन्ते, मदीया निमज्जितेति पृच्छति रामः हनुमन्तं। रामदूतस्य हनुमतः समाधानं, स्वामिन् भवसागरे यत्र भवतैव परित्यक्तस्य जीविनः निमज्जनं तु तथ्यमेव। अत्र भवता शिला परित्यक्ता, समुद्रे तस्य निमज्जनं स्वाभाविकम्। अत्र शिलायाः का कथा? भवता अर्थात् साक्षात् भगवताच्युतः सागरे निमज्जेदेव, तत्र किमपि न आश्चर्यम् इति अत्यन्तविनयेन कथयति। इदं किङ्करोचितं पारमार्थिकं समाधानं, किन्तु अत्र लौकिकानाम् अस्माकमपि कश्चन पाठः वर्तते। कार्यसाधनाय आत्मविश्वासः अत्यन्तम् आवश्यकः। यस्य जनस्य आत्मनि विश्वासः नश्यति स तावत् परमात्मा स्वयमपि स्यात्, तस्य तादृशजनस्य पराजयः निश्चितः। अत्र रामस्य कथं मन्नाम तथा प्रभावयुक्तमिति अयं संशयः, अर्थात् आत्मविश्वासनष्टकारी। अत एव रामेणापि कर्मणि अस्मिन् सफलता न प्राप्ता इत्यपि अस्याः घटनायाः एका दृष्टिः भवतु। यथा अस्माभिः पूर्वभागेषु चर्चितं, रामविषये अंशत्रयस्य प्रामुख्यं वर्तते: रामकथा, रामबाणः, रामनाम इति। अत्र अस्यां कथायां रामनामस्य प्रभावः दृश्यते सुस्पष्टतया। सेतुनिर्माणक्रमे अग्रे सेतोः निर्माणकार्यस्य परिसमाप्तेः कति दिनानि व्यतीतानि इति गणना अपि दीयते मूलरामायणे। सेतुनिर्माणकर्मणि प्रथमदिने 14 योजनपरिमितः सेतुः निर्मितः। एवमेव द्वितीये दिने 20 योजनानि, तृतीये दिने 21, चतुर्थे दिने 22, पञ्चमे दिने च 23 योजनानि। योजनानि इति देशस्य, अर्थात् कियद्दूरं सेतुः निर्मितः इत्यस्य परिमाणमिदं।
एवम् आहत्य 100 योजनपरिमितः सेतुः निर्मितः। एवं 5 दिनेषु 100 योजनदेश आयातयुतं सेतुः निर्मितः इति गणना अत्र स्पष्टा। बद्धस्य सेतोः परिमाणम् अर्थात् दैर्घ्यं, वैपुल्यम् इत्यादीनामपि उल्लेखः अस्माभिः वाल्मीकिरामायणे द्रष्टुं शक्यते। 10 योजनविस्तीर्णं 100 योजनमायतं ददृशुर्देवगन्धर्वाः नलसेतुं सुदुष्करं नलसेतुं कियत्परिमितम् इति लक्षितवन्तः इत्युक्तौ 10 योजनविस्तीर्णं 100 योजनमायतं। 100 योजनं तु पूर्वमेव गणना दत्ता। आयतं तस्य दैर्घ्यम् एवञ्च 10 योजनविस्तीर्णम्। एवं न भूतो न भविष्यति इति भङ्ग्या 100 योजनानां सुदीर्घः सेतुः वानराः अत्यन्तदुष्करे देशे अर्थात् सर्वदा ऊर्मिभिः चञ्चलिते सागरदेशे लीलया 5 दिनेषु उपकरणादीनाम् असहायस्सन्तः निर्मितवन्तः। अस्यैव प्रस्तावः देशिकैः इत्थमुक्तं प्रबलरिपुकलह कुतुकचटुल कपिकुल करतलतूलित हृतगिरिनिकरसाधित सेतुपथ सीमा सीमन्तित समुद्र। पदशः अर्थः कः इति पश्यामः। प्रबलः प्रकृष्टं बलं यस्य सः प्रबलो भवति, बलिष्ठः इत्यर्थः। रिपुः शत्रुः, कलहः सङ्ग्रामः। कुतुकेन अर्थात् कुतूहलेन आसक्त्या इति। चटुलाः चपलाः, उत्सुकाः सम्भ्रमाः इति, ससम्भ्रमं वर्तन्ते इति। कपिकुल कपीनां कुलम् अर्थात् अत्र सैन्यं। करतलं नाम हस्तं। तूलित कार्पासित इत्यर्थः। अत्र तेषाम् अतिबलपराक्रमत्वं स्पष्टं। हृतः आहृतः गिरिनिकरः पर्वतसमूहः साधितस्य विरचितस्य सेतुपथ सेतुमार्गः सीमया अर्थात् सीम्ना सीमन्तितः विभक्तः इत्यर्थः, पृथक् कृतः। समुद्रः महोदधिः येन सह। तात्पर्यमाहत्य प्रबलशत्रुजनैः योद्धुं कुतूहलेन वानरयूथेन अर्थात् तेषां हस्तैः चूर्णीकृतपर्वतानां समूहैः विरचितसेतुना संविभक्तः सागरः येन सह तस्य सम्बुद्धिः तस्य सम्बोधनम्। अत्र सेतुबन्धनं परिसमाप्तम्। अग्रे ससैन्यं राघवस्य लङ्कानगरप्रवेशः अग्रिमे भागे पश्यामः। स्वस्ति। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।